ॐ पितृस्तोत्र। ॐ अर्चेत नाम मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकान् नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी चेते सोमसूर्य अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणी तेभ्यो किलेभ्यो योगेभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः। ॐ अर्चेत नाम मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकान् नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी चेते सोमसूर्य अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणी तेभ्यो किलेभ्यो योगेभ्यः पितृभ्यो यथा मनसः
नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः। ॐ अर्चेतनाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोका नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसी चेते सोमसूर्य अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणी तेभ्यो किलेभ्यो योगेभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः। ॐ अर्चेतनाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोका नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसी चेते सोमसूर्य अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणी तेभ्यो किलेभ्यो योगेभ्यः
पितृभ्यो यथा मनसः नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः। ॐ अर्चेतनाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोका नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसी चेते सोमसूर्य अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणी तेभ्यो किलेभ्यो योगेभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः। ॐ अर्चेतनाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोका नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसी चेते सोमसूर्य अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणी
तेभ्यो किलेभ्यो योगेभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः। ॐ अर्चेतनाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोका नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी चेते सोमसूर्य अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणी तेभ्यो किलेभ्यो योगेभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः। ॐ अर्चेतनाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोका नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी चेते सोमसूर्य अग्निमूर्तयः जगत्स्वरूपिणश्च
पितृघणान्यश्चैव तथा ब्रह्मस्वरूपिणी तेभ्यो किलेभ्यो योगेभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः ॐ अर्चेतनाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोका नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्य अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणी तेभ्यो किलेभ्यो योगेभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः ॐ अर्चेतनाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोका नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्य अग्निमूर्तयः
जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणी तेभ्यो किलेभ्यो योगेभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः। ॐ अर्चेतनाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिष्टयोस्तथा सप्तर्षीणां तथा तेषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनाप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्योर्नभस्तथा देवा पृथिवीभ्यो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोका नमस्कृतान् अक्षयस्य सदा दात्रे नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तेभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनः अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी चेते सोमसूर्य अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणी तेभ्यो किलेभ्यो योगेभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्ते सुप्रसीदन्तु सुधाभुजः।